ॐ अस्य श्री हयग्रीवकवचमहामन्त्रस्य हयग्रीव ऋषिः अनुष्टुप् छन्दः श्री हयग्रीवः परमात्मा देवता। ॐ श्रीं वागीश्वराय नमः इति बीजम्। ॐ क्लीं विद्याधराय नमः इति शक्तिः। ॐ सौं वेदनिधये नमो नमः इति कीलकम्। ॐ नमो हयग्रीवाय शुक्लवर्णाय विद्यामूर्तये ओंकारायाच्युताय ब्रह्मविद्याप्रदाय स्वाहा। मम श्री हयग्रीव प्रसाद सिद्ध्यर्थे जपे विनियोगाः। ध्यानम्। कलशाम्बुधिसङ्काशं कमलायतलोचनं कलानिधिकृतावासं कर्णिकान्तरवासिनं ज्ञानमुद्राक्षवलयं शङ्खचक्रलसत्करं भूषाकिरणसन्दोह विराजितदिगन्तरं वक्त्राब्जनिर्गतोद्दाम वाणीसन्तानशोभितं देवता सर्वभौमं तं ध्यायेदिष्टार्थसिद्धये। कवचम्। हयग्रीवः शिरः पातु ललाटं चन्द्रमध्यगः शास्त्रदृष्टिर्दृशौ पातु शब्दब्रह्मात्मकश्रुति घ्राणं गन्धात्मकः पातु वन्दनं यज्ञसम्भवः जिह्वां वागीश्वरः पातु मुकुन्दो दन्तसंहतिः ओष्ठं ब्रह्मात्मकः पातु पातु नारायणोधरं शिवात्मा चिबुकं पातु कपोलौ कमलाप्रभुः विद्यात्मा पीठकं पातु कण्ठं नादात्मको मम भुजौ चतुर्भुजः पातु करौ दैत्येन्द्रमर्दनः ज्ञानात्मा हृदयं पातु विश्वात्मा तु कुचद्वयं मध्यमं पातु सर्वात्मा पातु पीताम्बरः कटिं कुक्षिं कुक्षिस्थ विश्वो मे बलिबन्धो वलित्रयं नाभिं मे पद्मनाभो व्याद्गुह्यं गुह्यार्थबोधकृत् उरु दामोदरः पातु जानुनी मधुसूदनः पातु जङ्घे महाविष्णुः गुल्फौ पातु जनार्दनः पादौ त्रिविक्रमः पातु पातु पादाङ्गुलिर्हरिः सर्वाङ्गं सर्वगः पातु पातु रोमाणि केशवः धातुन्नाडिगतः पातु भार्यां लक्ष्मीपतिर्मम पुत्रान् विश्वकुटुम्बी मे पातु बन्धुन् सुरेश्वरः मित्रं मित्रात्मकः पातु वह्न्यात्मा शत्रुसंहतिः प्राणान् वाय्वात्मकः पातु क्षेत्रं विश्वम्भरात्मकः वरुणात्मा रसान् पातु व्योमात्मा हृदगुहान्तरं दिवारात्रं ऋषिकेश पातु सर्वं जगद्गुरुः विषमे सङ्कटे चैव पातु क्षेमं करो मम सच्चिदानन्दरूपो मे ज्ञानं रक्षतु सर्वदा प्राञ्चां रक्षतु सर्वात्मा अग्नेयां ज्ञानदीपकः याम्यां बोधप्रदः पातु नैऋत्यां चिद्घनप्रभः विद्यानिधिस्तु वारुण्यां वायव्यां चिन्मयोऽवतु कौबेर्यां वित्तदः पातु ईशान्यां च जगद्गुरुः ऊर्ध्वं पातु जगत्स्वामी। पात्वधस्तात्परात्परः। रक्षाहीनं तु यत्स्थानं रक्षत्वखिलनायकः। एवं न्यस्तशरीरोऽसौ साक्षाद्वागेश्वरो भवेत्। आयुरारोग्यमैश्वर्यं सर्वशास्त्रप्रवक्तृतां लभते नात्र सन्देहो हयग्रीवप्रसादतः। इतीदं कीर्तितं दिव्यं कवचं देवपूजितम्। इति श्रीहयग्रीवकवचं सम्पूर्णम्।